जतर्पित भवन्ति मानो मध्यारीरिखदायुर्गन्तो अदतिर्द्यौरदितिरन्तरिक्षमदतिर्माता स पिता स पुत्रः विश्वे देवाः अदतिः पञ्चजना अदतिर्जातमदतिर्जनत्वं महद्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्पृथिवी देवाः शान्तिर्ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि यतः तमीहते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यो ॐ सहस्रवाता सा भूमि गुं सर्वत स्पृष्ट्वा स्वाङ्गलम् स्वाहा सुरके वेदगुं सर्वं यद्भूतं यद्भाव्यम् उदरं सनोदनेनाद्रोह स्वाहा ॐ एतावान्